जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। अस्य वेदमन्त्रस्य पदच्छेदं पश्यामः। यत् जाग्रतः दूरम् उदैति दैवं तत् उ सुप्तस्य तथा एव एति दूरं गमं ज्योतिषां ज्योतिः एकं तत् मे मनः शिवसङ्कल्पम् अस्तु। अस्य मन्त्रस्य अन्वयं पश्यामः। यत् जाग्रतः दूरम् उदैति तदुदैवं सुप्तस्य तथैव एति दूरङ्गमं ज्योतिषाम् एकं ज्योतिः तत् मे मनः शिवसङ्कल्पम् अस्तु। अस्य वेदमन्त्रस्य संस्कृतभावार्थं पश्यामः। मनुष्यस्य मनः जागरण अवस्थायां दूरं दूरं गच्छति, सुप्तावस्थायाम् अपि सुदूरं गत्वा प्रत्यागच्छति। तादृशं सुदूरगमनशीलं प्रकाशानां च केन्द्रम् अस्माकं मनः शुभसङ्कल्पैः युक्तं भवतु। सुखारथिरश्वा निवजन् मनुष्यान्नेनीयते शुभिर्वाजिन इव हृत्प्रतिष्ठन् जदजीरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। अस्य मन्त्रस्य पदच्छेदं पश्यामः। शुषारथिः अश्वान् इव यत् मनुष्यान् नेनीयते अभीषुभिः वाजिनः इव हृत्प्रतिष्ठं यत् अजिरं जविष्ठं तत् मे मनः शिवसङ्कल्पम् अस्तु। अस्य वेदमन्त्रस्य अन्वयं पश्यामः। यत् मनः शुषारथिः इव अश्वान् चालयति, यत् मनः अभीषुभिः वाजिनः इव मनुष्यान् नेनीयते, यत् हृत्प्रतिष्ठम् अजिरं जविष्ठं च अस्ति, तत् मे मनः शिवसङ्कल्पम् अस्तु। अस्य वेदमन्त्रस्य संस्कृतभावार्थं जानीमः। यथा चतुरसारथी अश्वान्
यथेच्छं चालयति तथैव अस्माकं मनः अस्मान् बलपूर्वकम् अत्र तत्र नयति। सदैव अस्माकं हृदये स्थितं तद् अमरम् अतिशयगतिशीलं च अस्माकं मनः शुभसङ्कल्पैः युक्तं भवेत्। प्रियमित्राणि, नमो नमः। अष्टमवर्गस्य रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं प्रथमपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति सुभाषितानि इति। सुभाषितानि इत्यत्र अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। अस्मिन् पदे सुभाषितानि इति पदद्वयम् अस्ति। सु इति पदस्य अर्थः भवति सुन्दराणि, मधुराणि, हितकराणि वा। भाषितानि इति पदस्य अर्थः भवति वचनानि। अनेन प्रकारेण सुभाषितानि इति पदस्य अर्थः भवति सुन्दराणि, मधुराणि, हितकराणि च वचनानि इति। श्लोकरूपेण एतानि सुन्दराणि वचनानि सूक्तिमञ्जरी, नीतिशतक, मनुस्मृति, शिशुपालवध, पंचतंत्र आदि ग्रन्थेभ्यः संगृहीतानि। एतानि सुन्दराणि, मधुराणि च सुभाषितानि अस्माकं व्यक्तित्वविकासाय, प्रोत्साहनाय च अमृतवचनानि सन्ति। अधुना सुभाषितपद्यानि पठामः, गायामः च। गुणा गुणज्ञेषु गुणा भवन्ति, ते निर्गुणं प्राप्य भवन्ति दोषाः। सुस्वादुतो याः प्रभवन्ति नद्यः, समुद्रमासाद्य भवन्त्यपेयाः। साहित्यसङ्गीत कलाविहीनः, साक्षात् पशुः पुच्छविषाणहीनः। तृणं न खादन्नपि जीवमानः, तद्भागधेयं परमं पशूनाम्। लुब्धस्य नश्यति यशः, पिशुनस्य मैत्री। नष्टक्रियस्य कुलमर्थपरस्य धर्मः। विद्याफलं व्यसनिनः, कृपणस्य सौख्यम्। राज्यं प्रमत्तसचिवस्य नराधिपस्य। पीत्वा रसं तु कटुकं, मधुरं समानम्।
जनयेन्मधुमक्षिकासौ सन्तस्तथैव समसज्जनदुर्जनानाम् श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति महतां प्रकृतिः सैव वर्धितानां परैरपि न जहाति निजं भावम् संख्यासु लाकृतिर्यथा स्त्रियां रोचमानायां सर्वं तद्रोचते कुलम् तस्यां त्वरोचमानायां सर्वमेव न रोचते। अधुना प्रत्येकं सुभाषितस्य विवरणं कुर्मः। प्रथमं सुभाषितं पश्यन्तु। गुणागुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः सुस्वादुतो याः प्रभवन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः। अधुना अस्य सुभाषितस्य पदच्छेदं कुर्मः। गुणाः गुणज्ञेषु गुणाः भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः सुस्वादुतोयाः प्रभवन्ति नद्यः समुद्रम् आसाद्य भवन्ति अपेयाः। इदानीम् अन्वयं पश्यन्तु। गुणा गुणज्ञेषु गुणा भवन्ति ते गुणाः निर्गुणं प्राप्य दोषाः भवन्ति सुस्वादुतोयाः नद्यः प्रभवन्ति समुद्रमासाद्य नद्यः अपेयाः भवन्ति। अधुना शब्दार्थान् पश्यामः। गुणाः इत्यत्र गुण इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। धर्मः स्वभावः अथवा वैशिष्ट्यम् इत्यर्थः। गुणज्ञेषु इत्यत्र गुणज्ञ इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः बहुवचनम् अस्ति, अर्थात् गुणयुक्तजनेषु। भवन्ति इत्यत्र भूधातुः लट्लकारः प्रथमपुरुषः बहुवचनं च वर्तते, सन्ति इति भावः। ते इत्यत्र तद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति। ते गुणाः इत्यर्थः। निर्गुणम् इत्यत्र निर उपसर्गः गुण इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। गुणहीनं जनम् इत्यर्थः। प्राप्य इत्यत्र प्र उपसर्गः आप् धातुः ल्यप् प्रत्ययः च वर्तते। लब्ध्वा अथवा मिलित्वा इत्यर्थः। दोषाः
इत्यत्र दोष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। दुर्गुणाः अथवा अनिष्टफलम् इत्यर्थः। सुस्वादुतोयाः इत्यत्र सुस्वादुतोया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। स्वादिष्टजलयुक्ताः इत्यर्थः। नद्यः इत्यत्र नदी इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् सरितः अथवा तरङ्गिण्यः। प्रभवन्ति इत्यत्र प्र उपसर्गः भूधातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। वहन्ति इत्यर्थः। समुद्रम् इत्यत्र समुद्र इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते, अर्थात् जलधिम् अथवा सागरम्। आसाद्य इत्यत्र आ उपसर्गः सद्धातुः णिच् ल्यप् प्रत्ययौ च स्तः प्राप्य इत्यर्थः। अपेयाः इत्यत्र न पेयाः इति विग्रहः। अपेया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। पातुम् अयोग्याः इत्यर्थः। अस्मिन् श्लोके ते इति विशेषणपदम् अस्ति। गुणाः इति विशेष्यपदं वर्तते। सुस्वादुतोयाः अपेयाः च इति पदद्वयमपि नद्यः इति पदस्य विशेषणपदं वर्तते। नद्यः च विशेष्यपदम् अस्ति। श्लोके सुस्वादुतोयाः इत्यत्र तोयाः इति पदं विशेषणत्वात् स्त्रीलिङ्गे प्रयुक्तं, परन्तु मूलपदं तु तोयम् इति नपुंसकलिङ्गे एव प्रयुज्यते। इदानीम् अस्य श्लोकस्य भावम् अवगच्छामः। गुणाः केषु सद्गुणाः भवन्ति? गुणाः गुणज्ञेषु सद्गुणाः भवन्ति। गुणज्ञेषु सद्गुणाः के भवन्ति? गुणज्ञेषु सद्गुणाः गुणाः भवन्ति। गुणाः गुणज्ञेषु केन रूपेण भवन्ति? गुणाः गुणज्ञेषु सद्गुणरूपेण भवन्ति। गुणाः कं प्राप्य दोषाः भवन्ति? गुणाः निर्गुणं प्राप्य दोषाः भवन्ति। श्लोके ते इति पदं केभ्यः प्रयुक्तं? श्लोके ते इति पदं गुणेभ्यः प्रयुक्तं। काः प्रभवन्ति? नद्यः प्रभवन्ति। नद्यः कीदृश्यः प्रभवन्ति? नद्यः सुस्वादुतोयाः प्रभवन्ति। काः अपेयाः भवन्ति? सुस्वादुतोयाः नद्यः अपेयाः भवन्ति। नद्यः कदा अपेयाः भवन्ति? नद्यः समुद्रम् आसाद्य अपेयाः भवन्ति। आसाद्य इति पदेन कः अभिप्रायः? आसाद्य अर्थात् प्राप्य इति अभिप्रायः। अधुना श्लोकस्य भावार्थं पश्यामः। गुणाः गुणिजनेषु सद्गुणाः भवन्ति, परन्तु ते एव गुणाः निर्गुणं जनं प्राप्य दोषाः भवन्ति। यथा नदीनां जलं यावत्पर्यन्तं नदीषु भवति तावत्पर्यन्तं तज्जलं मधुरं पातुं च योग्यं भवति, परन्तु तदेव जलं यदा समुद्रे पतति तर्हि तज्जलं पातुं योग्यं न भवति। इदानीं हिन्द्यर्थं पश्यन्तु। विद्वान और गुणी व्यक्तियों के पास जाकर गुण सद्गुण के रूप में परिवर्तित हो जाता है,
परंतु वे ही गुण गुणहीन व्यक्तियों के संसर्ग में दोषों के रूप में परिणत हो जाते हैं। यथा नदियों में मधुर स्वाद वाला पीने योग्य जल प्रवाहित होता है, परंतु वही जल समुद्र के जल में मिल जाता है तो खारा हो जाता है तथा पीने योग्य नहीं रहता है। The water flowing in the river is sweet and drinkable. Once it reaches sea, it acquires salty nature and hence becomes undrinkable. Similarly, qualities of a person remain a virtue in good company and they turn evil in bad company. अधुना द्वितीयं सुभाषितं पश्यामः। साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। आदौ अस्य पदच्छेदं कुर्मः। साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन् अपि जीवमानः तत् भागधेयं परमं पशूनाम् इति। अधुना अन्वयं पश्यन्तु। यः मनुष्यः साहित्यसङ्गीतकलाविहीनः अस्ति सः पुच्छविषाणहीनः साक्षात् पशुः इव अस्ति। तृणं न खादन्नपि सः जीवमानः अस्ति तत् पशूनां परमं भागधेयम् अस्ति। अधुना शब्दार्थान् पश्यामः। साहित्यसङ्गीतकलाविहीनः इत्यत्र साहित्यं संगीतं कला च साहित्यसङ्गीतकलाः ताभिः विहीनः साहित्यसङ्गीतकलाविहीनः इति विग्रहः। साहित्यम् इत्यत्र साहित्य इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् काव्यं नाटकं गीतम् इत्यादयः। संगीतम् इत्यत्र संगीत इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। संगीतविद्या इत्यर्थः। कला इत्यत्र कला इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् शिल्पं नृत्यं चित्रम् अभिनयः इत्यादयः। विहीनः इत्यत्र विहीन इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। रहितः इत्यर्थः। पुच्छविषाणहीनः पुच्छः विषाणं च ताभ्यां हीनः पुच्छविषाणहीनः इति। पुच्छः इत्यत्र पुच्छ इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् लाङ्गूलं पूंछ इति हिन्द्यर्थः। विषाणम् इत्यत्र विषाण इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् शृङ्गं सीङ्ग इति हिन्द्यर्थः। हीनः इत्यत्र हीन इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। रहितः इत्यर्थः। साक्षात् इति अव्ययपदं वस्तुतः अथवा प्रत्यक्षम् इत्यर्थं बोधयति। पशुः
इत्यत्र पशु इति उकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति जन्तुविशेषः। मूषकः, विडालः, कुक्कुरः इत्यादयः। तृणम् इत्यत्र तृण इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् घासः। न इति अव्ययपदं नहि इत्यर्थः। खादन् इत्यत्र खाद धातुः क्षत्रिप्रत्ययः पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति भक्षयन् इत्यर्थः। अपि इति अव्ययपदं भी इति हिन्द्यर्थः। जीवमानः इत्यत्र जीवधातुः शानचप्रत्ययः पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति जीवितः अस्ति इत्यर्थः। तत् इत्यत्र तद् इति सर्वनामदकारान्तशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। तृणम् अखादन् अपि जीवनम् इति भावार्थः। पशूनाम् इत्यत्र पशु इति उकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति जन्तूनाम् इत्यर्थः। परमम् इत्यत्र परम इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् अत्यधिकम्। भागधेयम् इत्यत्र भागधेय इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति भाग्यम् इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन श्लोकस्य भावं जानीमः। पशुः इव कः भवति? साहित्यसङ्गीतकलाविहीनः जनः पशुः इव भवति। साहित्यसङ्गीतकलाविहीनः जनः कीदृशः पशुः भवति? साहित्यसङ्गीतकलाविहीनः जनः पुच्छविषाणहीनः पशुः भवति। पशुः इव जनः तृणं न खादन् अपि कथं भवति? पशुः इव जनः तृणं न खादन् अपि जीवमानः भवति। परमं भागधेयं केषाम् अस्ति? परमं भागधेयं पशूनाम् अस्ति। किमर्थं पशूनां भागधेयम् अस्ति? साहित्यसङ्गीतकलाविहीनः सः पशुः तृणं न खादति, अतः पशूनां परमं भागधेयम् अस्ति, येन पशूनां भोजनं रक्षितं भवति। अधुना अस्य सुभाषितस्य भावार्थं पश्यामः। यः मानवः काव्यं, सङ्गीतं, शिल्पम्, अभिनयं वा न जानाति सः मानवः पुच्छं विषाणं च विना अपि वस्तुतः पशुः एव अस्ति। इदं पशूनां परमं सौभाग्यम् अस्ति यत् सः पशुः इव घासं न खादित्वा अपि जीवति। अनेन पशूनां भोजनं रक्षितं भवति। अस्य हिन्द्यर्थं पश्यन्तु। जो मनुष्य काव्य, संगीत, शिल्प, अभिनय आदि कलाओं को नहीं जानता, वह मनुष्य पूंछ और सींगों से रहित होने पर भी साक्षात पशु ही है। यह पशुओं का बड़ा सौभाग्य है कि वह घास न खाकर भी जीवित है। इससे पशुओं के भोजन की सुरक्षा हो गई है। श्लोकस्य आंग्लार्थं पश्यन्तु। The person who is bereft of literature, music and arts is evidently an animal without a tail or horn. That such a person survives without grazing grass is a good fortune of the actual animals. मित्राणि, एतावता अस्माभिः प्रथमपाठस्य प्रथमः भागः पठितः। पाठस्य अग्रिमे भागे
पुनः मिलामः। धन्यवादः।